दशकं 73 निशमय्यतवाधयानवार्तां वृषमार्ता पशुपालबालिकास्ताः किमिदं कथन्वितीमाः समवेता परिदेवितान्यकुर्वन् करुणानिधिरेष नन्दसूनुः कथमस्मान् विसृजेत् अनन्यनाथः बत न किमु दैवमेवमासीद् इति तास्त्वद्गतमानसा विलेपुः चरमप्रहरे प्रतिष्ठमानः सगपित्रा निजमित्रमण्डलैश्च परितापभरं नितम्बिनीनां शमयिष्यन् व्यमुचः सखायमेकम् अचिरादुपयामि सन्निधिं वो भविता साधुमयैव सङ्गमश्रीः अमृताम्बुनितौ निमज्जयिष्ये धृतमित्याश्वसिता वधूरकार्षीः सविषादभरं सयाञ्चमुच्चैः अतिदूरं वनिताभिरीक्ष्यमाणः मृदु तद्दिशि पातयन्नपाङ्गान् सबलो क्रूररथेन निर्गतो भूः अनसा बहुलेन वल्लभानां मनसा चानुगतोत वल्लभानां वनमार्तमृगं विषण्णवृक्षं समतीतो यमुना तटीमयासीः नियमाय निमज्य वारिणि त्वाम् अभिवीक्ष्यादरथेऽपि गान्धिनेयः विवशो जनिकिन्विदं विभोस्ते ननु चित्रं त्ववलोकनं समन्तात् पुनरेष निमज्य पुण्यशाली पुरुषं त्वां परमं भुजङ्गभोगे अरिगम्बुगदाम्बुजैः स्फुरन्तं सुरसिद्धौ गपरीतमालुलोके सतदा परमात्मसौख्यसिन्धो विनिमग्न प्रणुवन् प्रकारभेदैः अविलोक्य पुनश्च हर्षसिन्धोः अनुवृत्त्या पुलकावृतो ययौ त्वां किमु शीतिलमा महाञ्जले यत् पुलकोऽसौ इति चोदितेन तेन अतिहर्षनिरुत्तरेण सार्धं रतवासे पवनेश पाहि मां त्वं सर्वत्र गोविन्दनाम संकीर्तनं गोविन्द गोविन्द।